वीराय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगन्धाय च नमः प्रवर्तिने संयुक्तकेशाय च नमः सहस्राक्षाय च शतसम्पदे च नमो गिरिजाय च विभिष्टाय च नमो मेघुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जगाय च नमः शीघ्रियाय च शीघ्राय च नमः ऊन्याय च वस्त्रन्याय च नमः स्रोतस्याय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वैभाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमो भज्याय च